तावत् साम्प्रतं वार्ताः विस्तृतीकृताः। तमिलनाडुराज्यस्य करूर जनपदे ह्यः अभिनेतुः अथ टीवीके इत्येतस्य दलस्य च प्रमुखस्य थलपति विजय इत्येतस्य जनसभायाम् अधिकसम्मर्दकारणात् सम्भ्रमस्थितिः उत्पन्ना जाता, यस्मात् कारणात् तत्र 38 जनानां मृत्युः अभवत्। तत्र अत्यधिकसम्मर्दवशात् स्थितिः नियन्त्रणेन जाता। ततः जनसम्भ्रमस्थित्यां न केवलं 38 जनानामेव मृत्युः अभवत्, प्रत्युत अनेकजनाः व्रणिताः अपि, यत्र अनेकप्रकरणानि गम्भीराणि सूच्यन्ते। टीवीके इत्येतत् दलविरुद्धं तावत् आरक्षिबलेन तत्रत्यान् आयोजकान् उद्दिश्य आक्षिप्तं यत् 10,000-संख्याकानां जनानामेव उपस्थितेः सूचना अस्मभ्यमासीत्, परमत्र इतोपि अधिकाधिकजनाः आहूताः इति। तावत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या, उपराष्ट्रपतिः सीपी राधाकृष्णन् इत्यसौ प्रधानमन्त्री नरेन्द्र मोदी घटनामेतामालक्ष्य दुःखं प्रकटितवन्तः। तावत् तमिलनाडु प्रशासनेन मृतकपरिवारान् आलक्ष्य 10 लाख रूप्यकसहायता राशि प्रदानम् उद्घुष्टमस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः संयुक्तराष्ट्रमहासभां सम्बोधितवान्। संयुक्तराष्ट्रमहासभायाः एतद्धि 80तमं सत्रम् अस्ति। तावत् विदेशमन्त्री जयशंकरः एतस्यां महासभायां प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रतिनिधित्वं करोति इति ज्ञातव्यम्। संयुक्तराष्ट्रस्य स्थापनायाः 80 वर्षाणां सम्पूर्त्यवसरे आयोजितायाम् एतस्यां सभायां विदेशमन्त्री सङ्घटनस्य मूलभावनां सर्वादौ स्मृतवान्, स्मारितवान् अपि। The UN Charter calls on us not just to prevent war, but to build peace, not just to defend rights, but to uphold the dignity of every human being. It challenges us to stand as good neighbors, uniting our strength so that generations to come inherit a world of justice, of progress and of lasting freedom. अत्र क्रमे विदेशमन्त्री डॉक्टर एस जयशंकरः अग्रे अभिव्यक्तवान् यत् आतङ्कवादस्य शमनम् अस्माकं विशिष्टा हि प्राथमिकता अस्ति, यतः एतस्मिन् हिंसासहिष्णुताभयानां समावेशः भवति। असौ उक्तवान् यत् वस्तुतः पाकिस्तानदेशः वैश्विकातङ्कवादस्य केन्द्रभूतमस्ति इति। While asserting our rights, we must also firmly face up to threats. Countering terrorism is a particular priority because it synthesizes bigotry, violence, intolerance, and fear. India has confronted this challenge since independence, having a neighbor that is an epicenter of global terrorism. संयुक्तराष्ट्रमहासभायाः स्वके वक्तव्ये रशियादेशस्य विदेशमन्त्री सर्गेई लाव्रोव् इत्येषः तावत् तत्र प्रतिपादितवान् यत् भारतं संयुक्तराष्ट्रसुरक्षापरिषदः स्थायी सदस्यः भवेत् इति। लाव्रोव् इत्येषः संयुक्तराष्ट्रसुरक्षापरिषदि राष्ट्रपतेः व्लादिमीर् पुतिन् इत्यस्य प्रातिनिध्यं करोति। असौ अग्रे अकथयत् यत् भारतं वैश्विकराजनीत्याम् एका प्रमुखा शक्तिः अथ तस्य योगदानं वैश्विक शान्तये स्थिरतायै च महत्वपूर्णमस्ति इति। प्रधानमन्त्री नरेन्द्र मोदी ओडिशा राज्यस्य झारसुगुडातः भूयोपि 60,000-कोटिरूप्यकसंवलितानाम् अनेक विकासपरियोजनानां ह्यः शिलान्यासं शुभारम्भं च कृतवान्। तावत् प्रधानमन्त्री दूरसञ्चार सम्पर्क सौविध्य क्षेत्रे 67,000-कोटिरूप्यकसंवलितानां व्ययेन स्वदेशगतप्रविधिसाहाय्येन च निर्मितानां 97,000-संख्याकानां चलदूरभाषतन्त्रसम्बद्धानां 4G इत्येतस्य सम्पर्कसौविध्ययुतानां स्तम्भानामपि उद्घाटनं विहितवान्। एतेन हि पदक्षेपेण दूरस्थसीमावर्ति वामपन्थोग्रवादैः प्रभावितक्षेत्राणां सम्पर्कविहीनग्रामान् संयोजयितुं साहाय्यम् अवाप्स्यते। अत्र क्रमे प्रधानमन्त्री अनेक महत्वपूर्णाः रेलमार्गपरियोजनाः अपि राष्ट्राय समर्पितवान्।
अनुक्रमं तावदसौ बर्हामपुर उधना इत्यनयोः मध्ये अमृत भारत एक्सप्रेस इत्याख्याय विशेष रेलयानाय हरितध्वजमपि प्रदर्शितवान्। अष्टसङ्ख्याकानाम् IIT इत्येतत् संस्थानानां विस्तारपराम् आधारशिलाम् अपि प्रधानमन्त्री स्थापितवान्। सहैव असौ बर्हामपुर स्थितं MKCG इत्याख्यं चिकित्सकीय महाविद्यालयम् अथ सम्भलपुरस्थितं VIMSAR इत्याख्यं च चिकित्सालयं विश्वस्तरीय सौविध्य समन्वितेषु चिकित्सालयेषु परिवर्तनपरामपि आधारशिलां स्थापितवान्। एतेन सममेव प्रधानमन्त्री अन्त्योदय गृह योजनायाः अन्तर्गतं 50,000 संख्याकेभ्यः लाभार्थिभ्यः स्वीकृत्यादेशाः अपि वितरिताः। एतन्मध्ये प्रधानमन्त्री उक्तवान् यत् भाजपेति दलयुतं प्रशासनं निर्धनवञ्चितादिवासीनां प्रशासनमस्ति इति। भाजपा सरकार गरीब की सेवा करने वाली, गरीब को सशक्त करने वाली सरकार है। हमारा बहुत जोर गरीबों को, दलितों को, पिछड़ों को, आदिवासियों को मूल सुविधाएं पहुंचाने पर है। आज इस कार्यक्रम में भी हम इसके साक्षी बन रहे हैं। मुझे अभी यहां अंत्योदय गृह योजना के लाभार्थियों को स्वीकृति पत्र सौंपने का अवसर मिला। जब एक गरीब परिवार को पक्का घर मिलता है तो वर्तमान ही नहीं, भावी पीढ़ियों का जीवन भी आसान हो जाता है। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11:15 आकाशवाण्याः मन की बात इत्येतस्मिन् मासिके कार्यक्रमे देश-विदेशस्थानां जनैः साकं विचार-विनिमयं कुर्यात्। एतद्धि मासिकस्य रेडियो आकाशवाणी वस्तुतः कार्यक्रमस्य 68+100तमं संस्करणं भवेत् इति। मन की बात इत्येषः कार्यक्रमः यथानयम् आकाशवाणी दूरदर्शनयोः सर्वाभ्यः वाहिनीभ्यः सम्प्रसारितः स्यात्। लद्दाख क्षेत्रे जातानां हिंसकघटनानाम् अनन्तरं स्थितिः सामान्या जायमाना अस्ति। तावत् तत्र जनाः आपणेषु स्वकीयानि वस्तूनि क्रीणन्ति। अत्रावधौ आरक्षिबलानि, अर्धसैन्यबलानि च सूक्ष्मतया तत्र कार्यं कुर्वन्ति। उपराज्यपालः कवीन्द्र गुप्ता इत्यसौ उच्चस्तरीयोपवेशनस्य अध्यक्षतां कृत्वा तत्रत्यां स्थितिं समीक्षते। केन्द्रीय मंत्री अमित शाहः बिहारराज्यस्य अररियास्थले भाजपा इत्येतस्य दलस्य कार्यकर्तृभिः आयोजिते कार्यकर्तृसंवाद कार्यक्रमे सम्मिलितः अभवत्। असौ तत्र क्षेत्राणां भाजपादलीयैः सांसदैः, विधायकैः, मन्त्रिभिः, प्रमुखपदाधिकारिभिः च समं संवादं समाचरितवान्। तावत् शाहः दलस्य पदाधिकारिभ्यः अथ कार्यकर्तृभ्यः बिहार विधानसभा निर्वाचने विजयस्य अथ संघटनस्य प्रबलतायाः च मन्त्रं प्रदत्तवान्। अत्रावसरे केन्द्रीय गृहमन्त्री अमित शाहः अवदत् यत् अवैधप्रवेशपराणां निष्कासनं तु अस्माकं कार्यसूच्यां प्राथमिकतां भजते इति। भाइयों बहनों, राहुल और लालू जी के लिए चुनाव अपनी पार्टी को जिताने का चुनाव, लालू के बेटे को मुख्यमंत्री बनाने का चुनाव है। मगर हम सब भारतीय जनता पार्टी के कार्यकर्ताओं को इनके लिए ये चुनाव पूरे बिहार से घुसपैठियों को खदेड़ देने का चुनाव है। आप एक बार एनडीए को 2/3 बहुमत से जिता दो, मैं आपको वादा करता हूं, बिहार की पवित्र भूमि पर से ये घुसपैठियों को चुन चुन कर भगाने का काम भारतीय जनता पार्टी करेगी।
रेलमन्त्री अश्विनी वैष्णवः ह्यः सूरतनगरस्य सरोली क्षेत्रे बुलेट् ट्रेन् इत्येतस्याः रेलगतपरियोजनायाः निरीक्षणं कृतवान्। असौ तत्र संसूचितवान् यत् बुलेट् ट्रेन् परियोजनायाः प्रथमः भागः सूरतनगरतः बिलिमोरास्थलं यावत् भविष्यति, यः 27-अधिक-2000 यावत् प्रवर्तयिष्यते। एतस्य रेलस्थानकस्य विशिष्टा वार्ता एषा यत् अत्र सर्वाण्येव रेलयानानि स्थास्यन्ति, अथ इदं हि बृहत्तमं रेलस्थानकमपि इति। दुबईनगरे अद्य भारत-पाकिस्तान-दलयोः मध्ये क्रिकेट् क्रीडायाः ऐतिहासिकः सङ्घट्टविशेषः भविष्यति। एशिया कप् इत्येतस्यां प्रतियोगितायां सततं विजयम् अधिगतस्य भारतीयदलस्य उत्साहः शीर्षस्तरे अस्ति।